दूरान्तिकधीहेतुः एका नित्या दिगुच्यते इत्युक्तं दिशं निरूपयति दूरान्तिकेति दूरान्तिकधीहेतुः दूरान्तिका धीहेतु स्त्रीलिङ्गे उक्तं खलु दूरान्तिका च या बुद्धिः वर्तते तस्य हेतुः दिक् उच्यते सा तु एका भवति नित्या च भवति विभुपदार्थः अपि भवति दूरत्वम् अन्तिकत्वं च दैशिकं परत्वम् अपरत्वं बोध्यं तद्बुद्धेः असाधारणं बीजं दिगेव इदं दूरम् इदम् अन्तिकम् इति बुद्धिः वर्तते खलु अस्माकं तत्तु दूरं तदन्तिके वर्तते बुद्धेः एतादृशज्ञानानाम् असाधारणनिमित्तकारणं किं भवति दिक् भवति देशिकपरत्वापरत्वयोः असमवायिकारणसंयोगदाश्रतया लाघवात् एकादिक् सिद्ध्यति देशिकपरत्वापरत्वयोः असमवायिकारणसंयोग आश्रयमेव वर्तते अत्र यदा काले उच्यते तदेव अत्रापि दूरम् इत्युक्ते देशिकपरत्वं भवति अन्तिकम् इत्युक्ते देशिक अपरत्वं भवति तदा एते असमवायिकारणजन्ये भवति दैशिके परत्वापरत्वे असमवायिकारणजन्ये जन्यगुणत्वात् घटनिष्ठरूपवत् इति अनुमानं यदि वदामः दैशिकपरत्वापरत्वे अस्माकं पक्षे वर्तते असमवायिकारणजन्ये इति साध्यं भवति जन्यगुणत्वात् इति अस्माकं हेतुः भवति घटनिष्ठरूपवत् इति दृष्टान्तः यो यो जन्यगुणः सः सर्वोऽपि असमवायिकारणजन्यः इति खलु यदा घटनिष्ठरूपजन्यगुणत्वात् इति दृष्टान्तः तदा दिशा वस्तुनः संयोगः एव इत्युक्ते मूर्तपिण्डगतपरत्व अपरत्वयोः असमवायिकारणं तत्र उच्यते दैशिकविशेषणतासम्बन्धावच्छिन्न कार्यत्वावच्छिन्न कार्यता निरूपित तादात्म्यसम्बन्धावच्छिन्न कार्यता तादात्म्यसम्बन्धावच्छिन्नतया कारणता इति तादात्म्यसम्बन्धावच्छिन्नतया यत् निमित्तकारणं भवति तदेव अस्माकं दिक् भवति यदि दिक् पिण्डसंयोगापेक्षया पृथ्वीपिण्डसंयोगं वदामः चेत् लाघवमेव खलु अतिरिक्तरूपेण दिशः किमर्थं वक्तव्यम् अस्ति इति चेत् एवं नास्ति यतः पृथ्वी असंयुक्तपदार्थेष्वपि दैशिकपरत्वापरत्वयोः उत्पत्तिः भवति एतद् दूरं यदि पृथ्वी नास्ति आकाशे अपि यदि विमानं गच्छति तत्रापि दूरत्वं वर्तते खलु यदि जलेपि दूरत्वं वर्तते खलु दूरत्वम् अन्तिकत्वम् इति वर्तते खलु अतः पृथ्वी असंयुक्तपदार्थेष्वपि तत्तु संयुक्तं भवति जलं तु किन्तु तदापि दैशिकपरत्वापरत्वयोः उत्पत्तिः अस्ति इति तत्र व्यभिचारः भवेत् इति कारणात् तदा दिक् पिण्डसंयोगं तत्र वदन्ति दिक्कल्पनापेक्षया आकाशकालात्ममनसु एव अन्तर्भावः स्यात् अन्यत् अतिरिक्तरूपेण किमर्थं गौरवमेव खलु इत्युच्यते यदा अस्माभिः चिन्तितं काललक्षणी च यद्यपि आकाशकालः अस्माकं वदामः जीवात्मानः अनन्ताः मनसि च अनन्तानि तेषां तत्र यदि वदामः चेत् सर्वमपि वदामः चेत् अनन्तसंयोगः वक्तुं शक्यते तदा वदामः चेत् तत्र गौरवमेव भवेत् अतः लाघवात् दिक्कल्पना एव उचितं भवेत् अपि दिशः तदा अतिरिक्ततया उक्तम् आसीत् उतापि भेदात् एकापि प्राच्यादि व्यपदेशभाक् इत्युक्तं तदा दैशिकपरत्वापरत्वयोः असमवायिकारणसंयोगाश्रितयादि दिक् सिद्ध्यति इति भावः ननु यदि एकैव दिक् तदा प्राची प्रतीच्यादि व्यवहारः कथम् उपपद्यते इत्यतः दिक् एका इत्युच्यते दिक् तु नित्या अपि इत्युच्यते तदा प्राची प्रतीची अवाची उदीची एतादृशव्यवहाराः भवन्ति खलु तत् कथं सिद्ध्यति इत्युक्ते उपाधिभेदात् यदा क्षणोपाधिः स्वीकृतं काले अत्रापि दिशेपि उपाधिरेव वर्तते किम् उपाधिः कथं स्वीकृतम् चेत् यः पुरुषः एकत्र स्थित्वा तदा पश्यति तस्य उदयगिरिसन्निहिता या दिक् भवति सा दिक् तत्पुरुषस्य प्राची भवति तस्य व्यतिरिक्ता दशा भवति एवं उदयगिरि व्यवहिता या दिक् भवति सा प्रतीची इति उच्यते तदेव तत्पुरुषस्य मेरुसन्निहिता या दिक् दृश्यते सैव उदीची इति उच्यते तत् व्यवहिता तद् व्यतिरिक्ता दिक् अवाची इत्युच्यते
सर्वेषामेव वर्षाणां मेरुरुत्तरतः स्थितः इति दिशः एकत्व व्यवस्थापनम् इत्युच्यते। तदा यद्यपि तदा किमुच्यते अस्माकं काललक्षणे यदुच्यते चेत् तदैव अत्रापि वक्तुं शक्यते। अत्र विशेषगुणाः किञ्चिदपि नास्ति इति वदामः चेत् अकालत्वे सति अविशेषगुणः महती दिक् इत्यपि वक्तुं शक्यते। प्राच्यादिव्यवहारहेतुः दिक् अपि वक्तुं शक्यते। दूरान्तिकत्वधिहेतुः दिक् इत्यपि लक्षणं कर्तुं शक्यते। तत्तु एकं नित्यं विभुः इति उक्तमेव खलु। तदा तत्र सामान्यगुणाः वर्तन्ते। संख्या, परिमाण, पृथक्त्व, संयोग, विभागः सामान्यगुणाः वर्तन्ते। पूर्व-पश्चिमादिदिग्विभागः उपाधिरूपः इति अस्माभिः चिन्तितमेव खलु। अतः दिशा दिक् तु एका एव वर्तते। एतत् पूर्वादिदिशदिक्त्वं व्यवहारसिद्धं तद् औपाधिकमेव भवति। एकस्थानात् सर्वदिग्व्यवहारं दिशाम् अनन्तद्योतकं भवति। एकत्र स्थित्वा एव सर्वदिग्व्यवहारं भवति खलु, उत्तरं दक्षिणम् इति। अस्माकं तत्र चालनमपि न आवश्यकम्, एकत्र स्थित्वा एव वक्तुं शक्यते इति कारणात् तदेव सर्वेषामेव वर्षाणां मेरुत्तरस्थितः एकस्य एव दिशः तत्र एकत्र स्थित्वा वयं वदामः चेत् किं द्योतते, दिक् एका एव। उपाधिभेदात् वयमेव वदामः उदीचि, प्रतीचि, अवाचि, प्राची इत्यादिकम् अस्माकं व्यवहारे भवति इत्युक्तं। धन्यवादाः, नमस्काराः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। श्रीगुरुभ्यो नमः।